तर्हि शब्दस्यापि एवम् उपाधिभेदेन शक्तिद्वयं तद् एकं तु तस्य संज्ञा संज्ञां प्रकाशयति इत्यर्थे तस्य ग्राह्यत्वम् अस्ति शब्दस्य। तदनन्तरं पुनः अर्थं प्रकाशयति संज्ञिनं प्रकाशयति इति कृत्वा तस्य ग्राहकत्वमपि अस्ति। अर्थात् श्रोत्रेन्द्रियेण वयं यं शब्दं गृह्णीमः, यस्य शब्दस्य ग्रहणं कुर्मः, सः शब्दः वस्तुतः ग्राह्यः शब्दः। बुद्धौ यः किं वदति, बुद्धौ अर्थं गृह्यते, अर्थस्य ग्रहणं भवति, तद् वस्तुतः अर्थस्य बोधकं भवति, तद् वस्तुतः ग्राहकमिति उपाधिभेदेन तत्र द्विधा कल्पयति इत्यर्थः। अर्थात् संज्ञा अनन्तरं संज्ञि। संज्ञा तत् स्वयं भवति, तदनन्तरं सा संज्ञा अपरं संज्ञिनं बोधयति, अर्थं बोधयति इति तत् ग्राहकं भवति। तर्हि श्रोत्रेन्द्रियेण गृहीतः ग्राह्यमाणः शब्दः ग्राह्यं, तदनन्तरं बुद्धौ यस्य ग्रहणं भवति, यस्य शब्दरूपस्य, तद् वस्तुतः ग्राहकं भवति इति उपाधिभेदेन वस्तुतः वयं ग्राह्यं ग्राहकम् इति तत्र द्विधा तत्र शक्तिद्वयं तत्र कल्पितमस्ति शब्दे इत्यर्थः। अनन्तरम् एतयोः सम्बन्धः अपि पूर्वमेव निश्चितः भवति। यदा एका संज्ञा तस्य संज्ञा का अस्ति अथवा संज्ञिनः संज्ञा का अस्ति, एतत् सर्वं पूर्वमेव निश्चितं भवति। अत्र वयं किञ्चित् व्याकरणे स्वं रूपं शब्दस्य अशब्दसंज्ञा इति सूत्रं वयं कुर्मः। तत्र तस्मिन् विषये पुनः अग्रे इदानीं प्रतिपादनं भवति। अर्थात् ग्राहकयोः सम्बन्धः यः भवति, तद्बोधः भवति, तत् पूर्वमेव निश्चितः भवति। एतस्मिन् विषये पुनः इतोपि अग्रे विवरणं भवति। तर्हि इदानीम् अत्र केवलम् एतदुक्तम् आचार्येण। प्रकाशस्य यदा ग्राह्यत्वं ग्राहकत्वं भवति, शक्तिद्वयं भवति। यदा ग्राह्यत्वं ग्राहकत्वं च द्वे शक्ति तेजसो यथा, तथैव सर्वशब्दानाम् एते पृथक् इव स्थिते इति उक्तम्। वस्तुतः पृथक् नास्ति, एकमेव अस्ति, परन्तु उपाधिभेदेन तद्वयं भिन्नमिव कल्पयामः इति उक्तम्। तर्हि वयं तत्र पठामः एकवारं। ग्राह्यत्वं ग्राहकत्वं च तेजसो यथा तथैव सर्वशब्दानां ते पृथक् इव स्थिते। इदानीं तर्हि केवलम् एकस्य शब्दस्य स्वरूपेण अर्थस्य अवबोधः भवति वा? यदि एवं केवलम् एकस्य शब्दस्य स्वरूपावधारणेन, शब्दस्य स्वरूपधारणेन केवलं तेन अर्थबोधः न भवति। यदा इंग्लिश भाषायाः यः शब्दः अथवा भवन्तः न जानन्ति, तस्य शब्दस्य अर्थं भवन्तः पूर्वं न जानन्ति, तर्हि तस्य शब्दस्य उच्चारणेन अर्थबोधः न भवति। शब्दः श्रुतः, स्पष्टं श्रुतः, स्पष्टश्रवणाय उदाहरणं मलयाळ भाषायाम् अहम् एकं शब्दम् उक्तवान्, पूकुन्नु इति शब्दम् उक्तवान्। स्पष्टं श्रुतवान्, अहं किम् उक्तवान्, पूकुन्नु इति उक्तवान्। कः अर्थः? स्वरूपम् अवधारितवन्तः वयम्। अहम् उक्तवान्, तत्र श्रवणे कोऽपि दोषः नास्ति, सर्वे श्रुतवन्तः, पूकुन्नु इति अहम् उक्तवान्।
तर्हि शब्दस्य स्वरूपावधारणं तु जातं, परन्तु अर्थावधारणं तु न जातं। सत्यं खलु? अर्थावधारणं तु न जातं, स्वरूपः श्रुतः। अरे भवान् सम्यक् उक्तवान्, भवान् मधुरम् उक्तवान् इति वदति। कः अर्थः? अर्थः तु न ज्ञायते। कारणं किम्? तत्रैव पुनः अग्रिमविषयः, अर्थात् ग्राह्यस्य ग्राहकस्य संज्ञा संज्ञी, ग्राह्यस्य ग्राहकस्य च कश्चन सम्बन्धः पूर्वमेव यः गृहीतवान् अस्ति, स एव श्रुताद् शब्दाद् अर्थम् अवगन्तुं शक्नोति। संज्ञासंज्ञिनोः सम्बन्धं यः पूर्वमेव गृहीतवान्, स एव किं कर्तुं शक्नोति? श्रुताद् शब्दाद् अर्थस्य अवगमनं कर्तुं शक्नोति। अन्यथा तु बहु सरलम् आसीत्, कस्यापि भाषायाः पठनस्य आवश्यकता एव आसीत्। यः कोऽपि शब्दः श्रुतः तस्य अर्थबोधः भवति चेत् कियत् सरलम् आसीत्। तथा तु न भवति, तथा न भवति। कारणम् एतत् ग्राह्यग्राहक, एतस्य ग्राह्यस्य ग्राहकस्य च कश्चन सम्बन्धः अस्ति। सः सम्बन्धः यः पूर्वमेव गृहीतवान्, स एव किं कर्तुं शक्नोति? सस्यैव अर्थबोधः भवति इति अग्रिमकारिकायाम् अत्र आचार्यः प्रतिपादयति। एतत् कारिकाद्वयम् अत्र एतस्मिन् विषये भवति। 56-57 इति बोधकत्वनिर्णयः इति विषयः, शब्दस्य अर्थबोधकत्वनिर्णयः इति विषयः। कारिकाद्वयं तत्र अस्ति। अग्रिमा कारिका अस्ति। कारिकाद्वयं 56-57 शब्दस्य अर्थबोधकत्वनिर्णयः। एकां कारिकाम् इतोपि पश्यामः। वस्तुतः मम 9 वादने एक कार्यक्रमः अस्ति, तत्र गन्तव्यम्। अहं शीघ्रं करिष्यामि। एकं लघु कारिका, सरला कारिका। विषयत्वमनापन्नैः एकनिमेषः। विषयत्वमनापन्नैः शब्दैर्नार्थप्रकाश्यते, शब्दैः न अर्थः प्रकाश्यते। शब्दैः न प्रकाश्यते, न सत्यैव ते अर्थानाम् अगृहीता प्रकाशका। विषयत्वमनापन्नैः शब्दैर्नार्थ प्रकाश्यते, शब्दैर्नार्थ प्रकाश्यते इति मिलित्वा शब्दैर्नार्थ प्रकाश्यते। न सत्यैव ते अर्थानाम् अगृहीता प्रकाशका। तत्र यैः शब्दार्थयोः सम्बन्धं पूर्वम् अगृहीतः इति। अगृहीताः इति उक्तम्। अगृहीताः किम् अगृहीताः? यैः शब्दार्थयोः सम्बन्धः पूर्वम् इति अस्माभिः अध्याहार्यम्। यैः शब्दार्थयोः सम्बन्धः पूर्वम् एतावत्पर्यन्तम् अस्माभिः अध्याहारः करणीयः। तदनन्तरम् अगृहीताः इति अर्थः स्वीकरणीयः। किम् अगृहीताः? शब्दार्थयोः सम्बन्धम् अगृहीताः, शब्दार्थयोः सम्बन्धः पूर्वम् अगृहीताः। अर्थात् यदा भाषां शृणोति ततः पूर्वं तस्यां भाषायां शब्द अर्थयोः सम्बन्धस्य ग्रहणं पूर्वं न जातमस्ति। तस्य तेषाम् अगृहीता तेषाम्
तादृशानां ते शब्दाः अर्थात् श्रुताः ते शब्दाः सत्तया एव इत्युक्ते तेषां शब्दानां श्रवणमात्रेण अथवा तेषां शब्दानां सान्निध्येन किं भवति न अर्थप्रकाशकाः भवन्ति न अर्थप्रकाशकाः भवन्ति अर्थात् न सत्यैव न प्रकाशकाः इति न अर्थबोधकाः भवन्ति किमर्थं ते पूर्वमेव शब्दार्थयोः सम्बन्धं न जानन्ति शब्दार्थयोः सम्बन्धं न जानन्ति इति कृत्वा अगृहीतः सः तेषां ते शब्दाः सत्त एव न प्रकाशकाः भवन्ति अतः अतः किं भवति विषयत्वम् अनापन्नैः शब्दैः अर्थः न प्रकाश्यते विषयत्वम् अर्थात् अतः विषयत्वम् अनापन्नैः अर्थात् अस्य शब्दस्य अयम् अर्थः इति विषयत्वम् अनापन्नैः अनापन्नैः इत्युक्ते यस्य ग्रहणं पूर्वं न जातमस्ति तादृश अनापन्नैः अप्राप्तैः इत्यर्थः अनापन्नैः इत्युक्ते अप्राप्तैः इत्यर्थः अप्राप्तैः किम् अप्राप्तैः ग्राह्यत्वम् अप्राप्तैः कस्य ग्राह्यत्वं विषयत्वं ग्राह्यत्वम् अप्राप्तैः विषयत्वं नाम किमस्ति अस्य शब्दस्य अयम् अर्थः इति विषयत्वम् अथवा ग्राह्यत्वम् अप्राप्तैः अनापैः किं भवति शब्दैः तादृशैः शब्दैः विषयत्वम् अप्राप्तैः शब्दैः ग्राह्यत्वम् अप्राप्तैः शब्दैः अर्थः न प्रकाश्यते अर्थस्य बोधः न जायते यदा अहं पोकुन् इति शब्दः इदानीमपि भवतः बुद्धौ तिष्ठति तस्य अर्थबोधः न जातः गच्छति इत्यर्थः अर्थः न जायते इदानीं पोकुन्नु इति अहम् उक्तवान् तर्हि कः अर्थः गच्छति इत्यर्थः इदानीम् अर्थबोधः जातः यदा यावत्पर्यन्तं यदा जलम् इति अस्ति जलम् इत्यस्य वेल्लम् इति शब्दः दक्षिणात्यभाषासु वेल्लम् इति वदति तर्हि वेल्लम् इति वदति चेत् जलम् इति भवन्तः जानन्ति तर्हि अवगच्छति अन्यथा न अवगच्छति अन्यथा केवलं शब्दस्य सत्तया अर्थबोधः न भवति अर्थबोधस्य कारणं तु पूर्वमेव संज्ञा-संज्ञी सम्बन्धः ग्राह्य ग्राहक संबंधः तस्य बोधः वस्तुतः अर्थबोधस्य कारणं भवति अन्यथा तत् कार्यं न भवति इति तत्र शब्दस्य अर्थबोधकत्व विषये एका कारिका अत्र प्रतिपादिता एषा कारिका अत्यन्त सरला कारिका तत्र अधिक विषय विवरणं करणीयं नास्ति तत् स्पष्टम् अर्थात् शब्दार्थयोः ग्राह्य ग्राहक संबंधः भवति तयोः सम्बन्धः यः न गृहीतः तस्य तु अर्थबोधः न भवति केवलं शब्दस्य सत्तया अर्थबोधः तु शब्दस्य सत्तया न भवति विषयत्वम् अनापन्नैः इत्युक्ते विषयत्वम् अप्राप्तैः अर्थबोधः अप्राप्तैः शब्दैः अर्थः न प्रकाश्यते अर्थस्य प्रकाशनं तु न भवति अर्थः न प्रकाश्यते इत्युक्तम् अन्वयः यैः शब्दार्थयोः सम्बन्धः पूर्वम् अगृहीतः तथा करणीयं यैः शब्दार्थयोः सम्बन्धः पूर्वम् अगृहीतः तेषां ते शब्दाः सत्तया एव न प्रकाशकाः भवन्ति अतः विषयत्वम् अनापन्नैः शब्दैः विषयत्वम् अप्राप्तैः शब्दैः अर्थः न प्रकाश्यते अर्थस्य प्रकाशनत्वं नास्ति इत्यर्थः पश्यामि एतद् एकवारं पठामः
विषयत्वमनापन्नैः विषयत्वम् अनापन्नैः शब्दैर्नार्थ प्रकाश्यते तत्रैव ते अर्थानां न सतैव ते अर्थानाम् अगृहीता प्रकाशकाः गृहीता प्रकाशकाः अस्तु इदानीं वयम् अत्र तिष्ठामः मम इदानीम् एकं तु 9:00 जायमानमस्ति अपरन्तु मम इदानीं यदा मम तत्र दिनद्वयेन यत् शिबिरं चलति खलु अमेरिका राज्ये तस्य शिबिरस्य समारोपकार्यक्रमः अस्ति इदानीं